इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः सागर पोखरेलः। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य यूरोपीय परिषदः उपवेशने विशिष्ट अतिथित्वेन भागं गृह्णाति। केन्द्र सर्वकारेण राज्येभ्यः केन्द्रशासित प्रदेशेभ्यः च अद्यावधि 49,17,00,000,000 सूच्यौषधानि निःशुल्कतया प्रदत्तानि। देशे साम्प्रतं यावत् 73,16,00,000,000 जनेभ्यः सूच्यौषधं प्रदत्तम्। ट्रिप्स इत्यस्य नियमेषु शैथिल्येन वैश्विकस्तरे कोविड सूच्यौषधीनां समये उपलब्धता चिकित्सा सामग्रीणाम् उत्पादनता वर्धिष्यते। भारतीय वायुसेनया नौसेनया च कोविड सम्बद्ध स्वास्थ्योपकरणानां आवागमने सहयोगाय प्रयासाः तीव्रीकृताः। तृणमूल कांग्रेस दलस्य विधायकः विमान बन्दोपाध्यायः पश्चिम बंगाल विधानसभायाः अध्यक्षः चितः। अपि च द्वन्द्व क्रीडायां भारतस्य सीमा विश्लया महिलानां 50 किलो भारात्मकायां निर्बन्ध द्वन्द युद्ध प्रतियोगितायां टोक्यो ओलम्पिकाय चयनितास्ति। वार्ताः विशदीकृत्य। प्रिय श्रोतारः, समस्तेपि देशे पुनः समेधमानेन विकराल कोरोना संक्रमणेन जनसामान्याः भयाकुलाः दरीदृश्यन्ते। अतः भवन्तः प्रार्थ्यन्ते यत् सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, असावधानतां नैव आचरन्तु, सहैव सुरक्षायाः संकल्पत्रयं नूनमेव परिपालयन्तु। मुखावरकं सन्धारयन्तु, दैहिकदौर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि सावधानतापि। प्रधानमन्त्री मोदी अद्य यूरोपीय परिषदः उपवेशने विशिष्ट अतिथित्वेन भागं गृह्णाति। भारतीय संघस्य नेतृणां उपवेशनम् इदं दृश्यश्रव्य उपकरणमाध्यमेन प्रवर्तते। अस्य समायोजनं पुर्तगाल देशस्य प्रधानमन्त्रिणा एन्टोनियो कोष्टा महोदयेन कृतमस्ति। अवधेयास्पदमस्ति यत् पुर्तगाल देशः यूरोपीय संघस्य अध्यक्षः वर्तते। यूरोपीय संघस्य 27 राष्ट्राणां एतादृशम् उपवेशनम् इतः पूर्वम् एकवारमेव जातमासीत्। अद्य तनीयस्मिन् उपवेशने कोरोना महामार्याः उपशमने, स्वास्थ्य पर्यवेक्षणस्य पारस्परिक सहयोगे, सतत समावेशी विकासे, आर्थिक पक्षाणां सुदृढीकरणे, स्वीय हित सम्बद्ध क्षेत्रीयं वैश्विकं च पक्षेषु विचार विमर्शः सम्भाव्यते। केन्द्र सर्वकारेण राज्येभ्यः केन्द्रशासित प्रदेशेभ्यः च अद्यावधि 49,17,00,000,000 सूच्यौषधानि निःशुल्कतया प्रदत्तानि। एतेषु 65,16,00,000,000 सूच्यौषधानि साम्प्रतं यावत् जनेभ्यः प्रदत्तम्। स्वास्थ्यमन्त्रालयेन सूचितं यत् कोरोना महामार्याः निराकरणे सूच्यौषधवितरणम् अनिवार्यमस्ति। देशे सूच्यौषधवितरणाभियानस्य तृतीयचरणं प्रचलति। चरणेऽस्मिन् 18-वर्षतोऽधिकवयोमितेभ्यः सर्वेभ्यः जनेभ्यः कोविड सूच्यौषधस्य वितरणं समारब्धमस्ति। देशे विगत 24 होरासु 4,00,000+ कोरोना महामारीतः संक्रमिताः अभवन्। स्वास्थ्य एवं परिवार कल्याण मन्त्रालयेन उक्तं यत् कतिपयेषु राज्येषु केन्द्रशासित प्रदेशेषु च संक्रमणस्य संख्यायां वृद्धि कारणात् उपचाररतानां जनानां संख्यापि सततं समेधते तराम्। अद्य संख्येयं समेत्य समस्त संक्रमितानां तुलनायां आहत्य 17% संजातास्ति। स्वास्थ्य मन्त्रालयेन प्रतिपाद्यते यत् सम्प्रति 23,70,000,000+ जनाः कोरोना विषाणुना संक्रमिताः सन्ति। इमे संक्रमिताः जनाः केचन चिकित्सालयेषु उपचार्यमाणाः सन्ति चेत् केचन निजनिज गृहेषु एव एकान्तं सेवमानाः सन्ति। ह्यः प्रायः 18,00,000+ जनाः स्वस्थीभूय गृहं प्रत्यागताः। संस्कृतवार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र
अथ च न्यूज ऑन एआईआर चलदूरभाषीय चरिष्णुतन्त्रेपि श्रुतिगम्यो भविष्यति। ट्रिप्स इत्यस्य नियमेषु शिथिलतया वैश्विक स्तरे कोविड सूच्यौषधस्य समये उपलब्धतया सह आवश्यकीय चिकित्सा सामग्रीणाम् उत्पादनमपि वर्धिष्यते। भारतेन उक्तं यत् कोविड निदानस्य अनुसन्धानं बौद्धिक संपदा अधिकार ट्रिप्स इत्यस्य नियमेषु शिथिलतया वैश्विक स्तरे कोविड सूच्यौषधस्य समये उपलब्धतया सह आवश्यकीय चिकित्सा सामग्रीणाम् उत्पादनमपि वर्धिष्यते। विदेश सचिव हर्षवर्धन श्रृंगला अन्ताराष्ट्रिय शान्ति सुरक्षा बहुपक्षवादेन सह संयुक्त राष्ट्र केन्द्रित अन्ताराष्ट्रिय व्यवस्था इति विषयाधारितस्य संयुक्त राष्ट्र सुरक्षा परिषद उच्चस्तरीयोपवेशनं सम्बोधयन् प्रोक्तवान्। सः अग्रे प्रोक्तवान् यत् भारतेन महामार्याः अस्मिन् काले विकासशील देशेभ्यः जवेन सूच्यौषधस्य सुलभतायै ट्रिप्स सन्धे नियमेषु शिथिलतायै दक्षिण अफ्रीकया सह अन्ये सहभागिभिः साकं प्रयासाः विहिताः। श्रीमता श्रीगालेन प्रोक्तं यत् भारतेन विगतैकवर्षे विश्वस्य सार्ध एक शताधिक देशेभ्यः कोविड सूच्यौषधम् औषधम् उपकरणादीनि च उपलब्धीकारितानि सन्ति। विदेश सचिवेन प्रोक्तं यत् महामार्याः अस्यां द्वितीयायां लहर्यां देशाय आवश्यकानां वस्तूनां उपलब्धतायै राष्ट्रोयं साभारं साधुवादान् प्रकटयति। भारतीय वायुसेनया नौसेनया च उपकरणानां आवागमने सहयोगाय प्रयासाः तीव्रीकृताः। भारतीय वायुसेनया नौसेनया च साम्प्रतिक्याः कोविड स्थितेः मुक्त्यै प्राणवायुवाहनैः सह चिकित्सा उपकरणानां च आवागमनाय प्रशासनस्य सहायताः तीव्रीकृताः सन्ति। भारतीय वायुसेनायाः KC-17 विमानैः अस्मै उद्देश्याय देशान्ते साम्प्रतं यावत् चतुश्शताधिकवारं गमनागमनं कृतम्। येषु एकपञ्चशताधिक त्रिशत यात्राभिः प्रायशः 5,000 टनात्मक भारयुतानि ऑक्सीजन टैंकराख्यानि प्राणवायुवाहकानि निर्धारितस्थानेषु प्रापितानि। एतानि उड्डयनानि जामनगर, भोपाल, चंडीगढ़, पानागढ़, इंदौर, रांची, आगरा, जोधपुर, बेगमपेट, भुवनेश्वर, पुणे, सूरत, रायपुर, उदयपुर, मुंबई, लखनऊ, नागपुर, ग्वालियर, विजयवाड़ा, बड़ौदा, दीमापुर, हिंडनादिभ्यः स्थलेभ्यः विहितानि। नौसेनया च INS तलवार, कोलकाता, एरावत, कोच्चि, तवार, त्रिकंद, जलाश्व, शार्दूलादीन् अपि मित्रदेशेभ्यः ऑक्सीजन कंटेनर, पुनः पूरणी कंसंट्रेटर अपि च अन्योपकरणानां नयनाय योजिताः सन्ति। तृणमूल कांग्रेस दलस्य विधायकः विमान बन्दोपाध्यायः पश्चिम बंगाल विधानसभायाः अध्यक्षः चितः। अयं हि तृतीयवारं स्वीय कार्यभारं स्वीकरोति। नवनिर्वाचित विधानसभायाः प्रथमे सत्रे सर्वसम्मत्या ध्वनिमतेन अस्य चयनं जातम्। भारतीय जनता पार्टीति दलेन बहिष्कारस्य उद्घोषणा कारणात् अस्य विधायकैः सत्रे भागं न गृहीतम्। अन्ते च क्रीडावार्ताः। द्वन्द्वक्रीडायां भारतस्य सीमा विश्लया महिलानां 50 किलो भारात्मकायां निर्बन्ध द्वन्द्वयुद्ध प्रतियोगितायां टोक्यो ओलम्पिकाय चयनितास्ति। सा ह्यः बुल्गारियायाः सोफियायां विश्व ओलम्पिक क्वालिफायर चक्रे समाविष्टा आसीत्। प्रत्येक भारवर्गस्य अन्तिमचक्रे प्रविष्टारः मल्लक्रीडकाः एव ओलम्पिक क्रीडार्हाः भवन्ति। विनेश फोगाटः, सोनम मलिकः, अंशु मलिकश्च ओलम्पिक क्रीडायै पूर्वमेव चयनिताः सन्ति। वार्तायाः अन्ते पुनरेकवारं मुख्यवार्ताः। प्रधानमन्त्री मोदी अद्य यूरोपीय परिषदः उपवेशने विशिष्ट अतिथित्वेन भागं गृह्णाति। केन्द्रसर्वकारेण राज्येभ्यः केन्द्रशासित प्रदेशेभ्यः च अद्यावधि 49,17,00,000,000 सूच्यौषधानि निःशुल्कतया प्रदत्तानि। देशे साम्प्रतं यावत् 73,16,00,000,000 जनेभ्यः सूच्यौषधं प्रदत्तम् इति वार्ताः।